आज ऐका पितृपीडा निवारक स्तोत्र. ओम चैतन्य महापुरुषाय नमः. आर्चिनानां मूर्तानां पितॄणां तेजसाम नमस्यामि सदा तेषा ध्यानिनां दिव्यचक्षुषाम. इंद्रादिना च नेतारो दक्षमरीचयोस्तथा सप्तर्षीणां तथा नेषां तान् नमस्यामि कामदाम. मन्वादीनां मुद्रीणां मुनीन्द्राणां सूर्याचन्द्रमसस्तथा तान् नमस्याम्यहं सर्वान् पितॄन् स्फुदधावपि. नक्षत्राणां ग्रहाणां च वाटवग्न्यो नभस्तथा धावा पृथिव्यश्च तथा नमस्यामि कृताञ्जलि. देवर्षीणां जनिताश्च सर्वलोक नमस्कृतान् अक्षयस्य सदा दातून् नमस्य अहं कृताञ्जलि. प्रजापते कश्यपाय सोमाय वरुणाय च योगेश्वरभ्यश्च सदा नमस्यामि कृताञ्जलि. नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचाक्षसे. सोमधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगताम्यहम्. अग्निरूपास्तथैवान्यान् नमस्यामि पितॄन्महम्. अगिशोषं मयं विश्वं यत ऐतदशेषतः. ये तु तेजसि ये चैते सूर्याग्निमूर्तयः. जगत्स्वरूपिणः वैश्वस्तथा ब्रह्मस्वरूपिणः. तेभ्यो अखिलेभ्यो योगी पितृभ्यो यतमानसः. नमो नमो नमस्ते मे प्रसीदतु स्वधा भुज. इति पितृपीडा निवारक स्तोत्रम संपूर्णम्.